सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते कौमुदीयं विरच्यते। गतकक्षायां पंचमी विभक्तेः कानिचन सूत्राणि अधीतानि। ततः अस्माभिः उपपदविभक्तेः अपि अभ्यासः सम्यक्तया कृतः। तस्य एकवारं संक्षेपेण आवर्तनं कृत्वा षष्ठीविभक्तिं प्रति अद्य गच्छामः। इदं सूत्रम् अधीतं तद् दर्शयामि पुनः एकवारम्। सूत्रम् एवम् अस्ति। अन्य आरात इतर ऋते दिक्शब्द अंचूत्तरपद आच आहि युक्ते एते शब्दाः यदि उपयुज्यन्ते एतैः शब्दैः सह पंचमी विभक्ति कर्तव्या। अपादान तत्र अपादानम् इत्यादिकं कृत्वा एतैः शब्दैः सह सर्वदा पंचमी विभक्ति भवति। उदाहरणं किम्? अन्य शब्द यदि उपयुज्यते कृष्णात् अन्यः, कृष्णात् अपरः, कृष्णात् भिन्नः अथवा कृष्णात् इतरः इति तस्य अर्थः। कोऽपि शब्दः उपयोक्तुं शक्यते कृष्णात् भिन्नः, रामात् भिन्नः। बलरामः रामात् भिन्नः नाम किं? बलरामः श्रीरामात् भिन्नः, परशुरामात् भिन्नः, परशुरामः श्रीरामात् दशरथपुत्रात् भिन्नः। तथा वाक्यं कर्तुं शक्यं। बहूनि वाक्यानि तत्र कर्तुं शक्यानि। आरात् आरात् इत्यस्य अर्थद्वयं भवति। अर्थद्वयं किम् उक्तं मया? दूरार्थे अपि आरात् शब्दः प्रयुज्यते, तथा यदि समीपे वर्तते तस्य कृते अपि आरात् शब्दः। दूरे, ग्रामात् दूरे मम गृहम् अस्ति, अथवा तस्य एव आरात् शब्द तत्र प्रयुज्यते चेत् ग्रामात् आरात् मम गृहम् अस्ति। एवं वाक्यं कर्तुं शक्यते। दूरम् इति वक्तुं, तथैव समीपे इति वक्तुम् अपरम्। ग्रामात् आरात् अथवा मन्दिरात् आरात् मम गृहम् अस्ति। वाक्यं तु एवमेव भविष्यति। आरात् शब्दः प्रयुज्यते, किन्तु तत्र दूरे वर्तते उत समीपे वर्तते तत् कांटेक्स्ट द्रष्टव्यः। अस्तु, तृतीयः शब्दः पुनः इतरः शब्दः। जी, अर्थ सेम आरात दूर आणि आरात् शब्दस्य दूरे समीपे। हाँ, दूरे समीपे शब्द तो एकः एव, किन्तु तस्य अर्थः। अस्तु, कुत्र कस्मिन् अर्थे आगच्छति तत्तु कांटेक्स्ट दृष्ट्वा एव ज्ञास्यते, अन्यथा न। अग्रिमः अन्य शब्द तत्र प्रथमः शब्द एव आसीत् अन्य। अस्य अर्थः भवति भिन्नः, डिफरेंट, राइट? सो अगेन दे हैव यूज्ड इतर शब्द. What is the purpose of using itara shabda? They say it is for prapanchartham. It is for clarity, to make it clear. Even anya shabda you can use, as well as itara shabda can be used for bhinnartha, and it is for clarity. They have again put it into udharanam, and collectively they are giving example. Anyah, bhinnah, itarah. These are similar words.
So Krishnat Anyah you can use, Krishnat Bhinnah you can say, अथवा Krishnat Itarah. That way, any of them can be used in sentence, right? Okay. आरात् इत्यस्य अर्थः किम्? अमरकोशे तस्य दूर समीपयोः इति अर्थद्वयं. दूरमपि अर्थः, समीपः इति अर्थः. कस्मात् ज्ञातः? अमरकोशे अयम् अर्थः भवति. आरात् इति शब्दस्य अर्थद्वयम्. ऋते, ऋते इत्यस्य कः अर्थः? अमरकोशे एवं वदन्ति, ऋते वर्जने. वर्जने नाम विदाउट, विदाउट कृष्ण. कृष्ण विना. हाँ वदन्तु. No, no. Actually, Vina, Rute, हाँ विना, similar. विना शब्दः यदा प्रयुज्यते, विना शब्दयोगे द्वितीया अपि भवति, तृतीया अपि भवति, पंचमी अपि भवति. किन्तु ऋते शब्द यदा प्रयुज्यते वाक्ये तदा पंचमी एव कर्तव्या इति नियमः. यत्र कुत्रापि ऋते शब्द दृश्यते तत्र पंचमी एव भवेत् इति नियमः, व्याकरण नियमः. किन्तु ऋषि महर्षैः महर्षिभिः कुत्रचित् तथा प्रयोगः न कृतः. तत्तु आर्षप्रयोगः भवति. आर्षप्रयोगात् साधुप्रयोगः. किन्तु तादृशः प्रयोगं यदि वयम् इच्छामः चेत् सः साधु न. उदाहरणं किं? गीतायाम् एकम् उदाहरणम् आसीत्, पश्यन्तु. ऋतेऽपि त्वां न भविष्यन्ति सर्वे. हे अर्जुन, यदि त्वं न योत्स्यसे, यदि युद्धं न करिष्यति भवान्, तदापि एते सर्वेपि मरिष्यन्ति एव इति भगवान् श्रीकृष्णः अर्जुनं प्रति वदति. ऋतेऽपि त्वां, त्वां ऋते, त्वाम् इति द्वितीयान्तम्. त्वं युवां यूयं त्वाम् इति द्वितीया. त्वां त्वा युवां वां युष्मान् वः, तत्र द्वितीया कृता. केन कृता? भगवता व्यासेन कृता. किन्तु भगवान् व्यासः महर्षिः. महर्षि इति कृत्वा सः प्रयोगः साधुप्रयोगः. किन्तु तं प्रयोगम् अनुसृत्य एव अहमपि वाक्यं कर्तुम् अर्हामि किम् इति प्रश्नश्चेत् न. ते ऋषयः इति कृत्वा तेषां प्रयोगः साधु. यदा ते अपशब्दमपि उपयोजयन्ति, ज्ञानेश्वर महाराजः एतस्मिन् विषये वदति. यदि कश्चन महात्मा वर्तते, सः महात्मा अन्यान् उपदेष्टुं यदि अपशब्दान् यदि प्रयुज्यते, ते अपशब्दाः न. सः वदति, तया चे बिसाट शब्द सुखे मनोयेति वेद. You cannot call it apashabda. They are like Vedas. Why? Because they are going to, those words have some purpose, isn't it? They want to give some upadesha. That's how they might be using apashabda, but those apashabdas also become Veda. Tayache bisat shabda, bisat, whatever they use. Sukhe manoyeti Veda. But we have to empathize on that word. Tayache. Tayache konache? Then we have to get the context. That kind of Purusha who has great qualities, Daivi Sampat, etc., etc., whatever. So we cannot use Tvam, Dvitiya we cannot use along with Rite. That was the main purpose of saying this story. Okay. So whenever Rite Shabda comes, we have to do Panchami, that is for sure. So thereafter, Purva Shabda, Dishawachak यः कोऽपि शब्दः भवति अधुना, तस्य शब्देन सह, तेन शब्देन सह सर्वदा पंचमी कर्तव्या. पूर्वः, ईस्ट, द ईस्ट ऑफ विलेज. सो पूर्वः ग्रामात्, ग्रामात् पूर्वः, ग्रामात् दक्षिणः, ग्रामात् उत्तरः इत्यादिकं कर्तुं शक्यं. पूर्वशब्दः अयं दिशावाचकः अपि अस्ति, कालवाचकः अपि भवति. तेन सह एवमपि वाक्यं कर्तुं शक्यं. यदा कालवाचकः भवति तदा कथं कर्तव्यं? चैत्रात् पूर्वः फाल्गुनः. फाल्गुन मंथ इज बिफोर चैत्र. चैत्र यस. वैशाखः चैत्रात् परः अथवा फाल्गुनात् परः
चैत्रः इति त्रिधा वाक्यं कर्तुं शक्यं। प्रथमं वाक्यं चैत्रात् पूर्वः, अत्र पूर्वशब्द दिशावाची नास्ति, कालवाचकः वर्तते। एकम् उदाहरणं, चैत्र मासानन्तरं किम् आगच्छति? चैत्रवैशाखः। सो चैत्रात् परः, परशब्दयोगे अपि पञ्चमी कर्तुं शक्यं, कालवाचकः परशब्दः। अस्तु, ततः अवयववाची योगे अपि यदा पूर्वशब्द अवयववाची भवति तदा तु तत्र पञ्चमी विभक्ति न कर्तव्या। कस्मात् न कर्तव्यः? कः नियमः तत्र इति चेत् तत्र प्रमाणं वदन्ति तस्य परमाम्रेडितम् इति पाणिनिसूत्रं वर्तते। तत् सूत्रनिर्देशात् उदाहरणम् एवं प्रदीयते। पूर्वं कायस्य, तत्र कायाः इति कायायाः इति न वदन्ति, कायस्य, क्षम्यतां, कायात् इति न वदन्ति, कायस्य इति वदन्ति। कस्मात्? अवयवः वाची अयं शब्दः अस्ति इति कृत्वा तस्य योगे तत्र पञ्चमी न कर्तव्या। अवयववाची अस्ति इति कृत्वा तत्र षष्ठी इत्यादिकं सम्बन्धं दर्शयितुं क्रियते। एकः नियमः। अपरमधुना अञ्चु इति भवन्तः अन्यत् एवम् अवगच्छन्तु, तत्र दिक्शब्दवाची प्राक्शब्द, प्रत्यक्शब्द इत्यादिकं सर्वं वर्तते। प्राक्शब्द यदा प्रयुज्यते, प्रत्यक्शब्द यदा प्रयुज्यते, तैः शब्दैः सह पञ्चमी विभक्ति कर्तव्या। ग्रामात् प्राक्, प्राक् नाम ईस्ट, द ईस्ट ऑफ द विलेज. Pratyak means what? The west of the village. That way we need to understand. Again, there is another pratyaya, ach pratyaya. If we add that, it becomes dakshina. Dakshina shabda, ach pratyaya is added, dakshina, it became dakshina. Dakshina means what? Direction. Dakshina direction. Okay. Ahi, there is again one more pratyaya, ahi pratyaya. If you add with dakshina shabda, it will become dakshinahi. Meaning is same, dishavachakayam shabda. Whenever you use dakshina shabda or dakshina shabda or dakshinahi shabda, need to use panchami vibhakti, that is for sure. That's it. Gramasya dakshinasyam dishi अथवा दूरे, दक्षिणस्यां दिशि दूरे किमस्ति? अर्थः एवं करणीयं। तत्र दक्षिणस्यां दिशि, तत्र दूरे, ग्रामात् दूरे मम गृहम् इत्यादिकम् अस्ति, एवं वक्तव्यम्। अस्तु, अंचु इत्युक्ते किम्? दिशावाचक अयम् अपि शब्दः। तत् प्रयुज्यते तदा वाक्यं तत्र एवं रूपं साध्यते। प्राक्, प्रत्यङ्, उदञ्च, प्रत्यङ्च इत्यादिकं रूपं तत्र अनेन निर्मीयते। अस्तु, अन्तिमं वाक्यं तत्र पुनः ततः किम् अवगन्तव्यं चेत् प्रभृति इति एकः शब्दः आयाति। प्रभृति नाम आरभ्य, स्टार्टिंग फ्रॉम, राइट। प्रभृति शब्द यदा यदा उपयुज्यते तदा तदा पंचमी कर्तव्य। उदाहरणं किं प्रदत्तम् आसीत्? अत्र पाणिनिवर्यैः एवम् उक्तं, भवात् प्रभृति। प्रभृति नाम किम्? आरभ्य वा सेव्यः हरिः, हरिः सेव्यः। कदा आरभ्य? भवात् प्रभृत्य, यदा यदा संसारः आरभ्यते। संसारः कदा आरभ्यते? यदा मनुष्यः जनि प्राप्नोति, जन्म प्राप्नोति, तदा आरभ्य तस्य संसारः आरभ्यते। हरिः सेव्यः, हरेः सेवनं कर्तव्यं। कदा आरभ्य इति चेत् भवात् प्रभृति नाम किं? जन्मनः आरभ्य हरिः सेव्यः इति अर्थः। तदेव स्पष्टीकरोति। प्रभृति शब्दयोगे तत्र किं कर्तव्या? पंचमी विभक्ति प्रयोक्तव्या। उदाहरणं किं? तदेव भवात् प्रभृति, प्रभृति इत्यस्य आरभ्य इति अर्थः क्रियते, वा हरिः सेव्यते। प्रभृति शब्द उपयुज्यते अथवा आरभ्य शब्द, वॉट एवर यू वांट टू यूज, यू कैन यूज।
प्रवृत्ति अपि कर्तुं शक्यम्, आरभ्य अपि कर्तुं शक्यम्, किन्तु तेन सह किं कर्तव्यं? पञ्चमी कर्तव्या। कुत्र पञ्चमी दृश्यते? अत्र भवशब्द इति अत्र प्रयुक्तः खलु। भवः इति शब्दः, तेन साकं पञ्चमी किं? रामात् तथैव भवात् इति। भव इत्यस्य कः अर्थः? संसारात् अथवा जन्मनः आरभ्य। जन्मनः इति अर्थं कथम् आनीतं? भगवत्पूज्यपादाः संसारस्य व्याख्यां कुर्वन्ति। पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे। इह संसारे, दिस इज कॉल्ड संसार। खलु दुस्तारे कृपया पारे पाहि मुरारे, है कि नहीं? सो एक्चुअली देयर इज अ रिक्वेस्ट, हे पारे, पाहि, पाहि नाम रक्षणं कुरु, मम रक्षणं कुरु, मम रक्षां कुरु इति। तस्मात् इह संसारे, in this संसार, विच संसार? पुनरपि जननं पुनरपि मरणम् इत्यादिकं सर्वम्। अस्तु, अन्यानि उदाहरणानि बहूनि वक्तुं शक्यानि। सूर्योदयम् आरभ्य अस्तमयात् जपति, नाम he starts japa from Suryodaya till Astamaya, right? Okay, there is another sutra, apa pari bahi, बहिः अंचवः। अप परि एतैः उपसर्गैः तत्र सूत्राणि आगमिष्यन्ति। अहं त्यजामि अधुना तानि सूत्राणि। षष्ठीं प्रति गच्छामः, ततः अनन्तरं कर्म प्रवचनीय इति यद्यत् त्यक्तम् अस्माभिः तस्य पुनः अध्ययनं वयं करिष्यामः एव। किन्तु एवं स्मरन्तु, बहिः शब्दः यदा आगच्छति, बहिः शब्दयोगे अपि किं कर्तव्या? पंचमी विभक्ति प्रयोक्तव्या। ग्रामात् बहिः, गृहात् बहिः गच्छामि, ग्रामात् बहिः गच्छामि, कार्यालयात् बहिः स्थान यानम् अस्ति इत्यादिकं कर्तुं शक्यम्। अस्तु, एतानि सूत्राणि भविष्यन्ति, तानि अहम् अधुना अनन्तरं पठामः। एतत् सूत्रं तु मुख्यं वर्तते, किन्तु कर्मप्रवचनीय यदा यदा पठिष्यामः तदा तस्य पुनः आवर्तनं करिष्यामः। एतत् तु सरलं वर्तते, बहु सरलम् अस्ति इति कृत्वा एतत् पाठयामि वा? एतत् करिष्यामः। पृथक् विना, तत्र मध्ये मध्ये एवं स्थापनीयं कदाचित्। पृथक् विना नानाभिस्तृतीया, एतैः शब्दैः सह तत्र तृतीया विभक्ति कर्तव्या। कैः शब्दैः सह? पृथक्, विना, नानाभिः, नाना इति शब्दत्रयम्। तृतीया अन्यतरस्याम्, तृतीया भवति, किन्तु कथं भवति? अन्यतरस्याम्। अन्यतरस्याम् इत्यस्य कः अर्थः? विकल्पेन, अनुवृत्ति इत्यादिकं तत्र भवति। सूत्रार्थः एवम् अस्ति, एभिः नाम एतैः शब्दैः योगे तृतीया स्यात्, पंचमी द्वितीये च। अधुना यदा यदा पृथक् शब्द, विना शब्द, नाना शब्द प्रयुज्यते तदा तदा किं भवति? तृतीया भवति। अस्तु, तृतीया, अयं विषयः तु पंचमी विभक्तेः प्रचलति खलु। न, चकारग्रहणेन तत्र किं कर्तव्यं? पंचमी अपि भवति, द्वितीया अपि भवति। द्वितीया, तृतीया, पंचमी। अन्यतरस्यां ग्रहणं समुच्चयार्थम्, अन्यतरस्याम् इति शब्दः प्रयुक्तः। अन्यतरस्यां नाम विकल्पेन भवति। एक्चुअली देशे समुच्चयार्थं पृथक् शब्देन अपि सह, पृथक् शब्देन सह अपि, विना शब्देन सह अपि, नाना शब्देन सह अपि तेषाम् एकत्र ग्रहणं कर्तव्यं। केन शब्देन? अन्यतरस्याम् इति शब्देन। अस्तु, पंचमी द्वितीये अनुवर्तेते, पंचमी अपि भवति, द्वितीया अपि भवति इति तस्य अभिप्रायः। तस्य अनुवृत्तिः अत्र स्वीकर्तव्या।
उदाहरणं किम् उच्यते? पृथक् रामेण, पृथक् रामात्, पृथक् रामम्। अधुना भवन्तः अर्थं जानन्ति एव। पृथक् इत्यस्य कः अर्थः? विदौट्। सी फॉर विदौट देर आर डिफरेंट। सेपरेट। पृथक् मीन्स डिफरेंट अथवा विदौट। रामात् पृथक्, रामात् क्षम्यतां, तत्र नाना, एक निमेषम् एकम्। सर्वत्र विदौट विदौट इति मया स्थापितं, मराठीमध्ये आपण वेगवेगळं असं म्हणतो. तुमच्याकडे मराठी पुस्तक आहे का? हा, नाही, म्हणजे पृथकचा अर्थ ते भगवद्गीतेच्या पुस्तकात वेगळा. पृथक् एकवारम् एक पश्यामि। शङ्खान् दद्मो पृथक् पृथक्। पृथक् पृथक् तत् भिन्न भिन्नः इति एव, डिफरेंट डिफरेंट इति अर्थः भवति। अत्र तु तथा भेदवाचकः शब्दः इति उच्यते तावदेव। भेदवाचकः शब्द पृथक् नाम डिफरेंट इति कर्तव्यम्। अस्तु, इत्र क्षम्यतां, विदौट् इति शब्दं निष्कासयामि। विना इत्यस्य विदौट् इति सम्यक् साधु भवति। नाना इत्यस्यापि विदौट् अर्थः न भवति। एकवारं तत्र अष्टाध्यायी.com मध्ये पश्यामि। हम लोग ऐसे बोलते हैं ना मराठी में कि वाक्य पृथक्करण, ऐसा अपन म्हणतो, वैसे उसका अलग करना है, राइट? उसको सेपरेट करना, अलग करना, ऐसा अर्थ होता है। लेकिन ये वासुदेव जी ने कहाँ से लिया है पता नहीं। देवदत्तात् पृथक् एवं अर्थं कुर्वन्तु। पृथक् इत्यस्य भिन्नः, डिफरेंट इति अर्थः कुर्वन्तु पृथक् इति शब्दस्य। विना शब्दस्य विदौट् इति एव अर्थः। नाना शब्दस्य देवदत्तात् नाना, भिन्नः, नाना इत्यस्य पुनः भिन्नः इति अर्थं कुर्वन्तु, डिफरेंट। ओके, what is the, are you able to see this? ashtadhyay.com. बालमनोरमायां किं वर्तते? विवक्षपदानि भेदार्थकाः शब्दाः तावदेव तैः उक्तम्। ओके, तत्त्वबोधिनीकाराः के वदन्ति? नाना नाना नारीं निष्फला लोकयात्रा। काशिका किं वदति? देवदत्तात् नाना इति वदन्ति तेपि। वासुदेवशास्त्री इत्यस्मात् स्वीकृतः अयम् अर्थः। नाना इत्यस्य डिफरेंट इति अर्थः कर्तव्यः। अत्र ततः कृतः वर्तते, पश्यन्तु। रामात् अथवा रामेण रामं वा, तत्तु तृतीया अपि भवति, पंचमी अपि भवति, द्वितीया अपि भवति, तत्तु साधु एव। कथं? विना, पृथक्, नाना वा, नाम either we can say without or different. So here vina shabda can be translated as without, and pruthak and nana can be taken as different. Okay, that way. Let me make it clear in that slide.
डिफरेंट, राइट। ओके, उदाहरणानि पश्यामः अधुना। रामात् रामेण रामं भवति अथवा भवत्यः, either you can use रामात्, you have to use only one form, either panchami or tritiya or dvitiya. They have collectively given a sentence to say even panchami can happen, tritiya can happen, or tritiya can happen, right? So ramat vina, ramat prathak, ramat nana. एकमेकं वाक्यं कुर्वन्तु। पृथक् उपयुज्य, नाना उपयुज्य, विना उपयुज्य, अर्थपूर्ण वाक्यं। Sir, may I? Yes, please. प्रकृत्याः पृथक् पुरुषः। हाँ, प्रकृत्याः पृथक् पुरुषः। साधु। कुत्र उपलभ्यते अयं विचारः? कस्मिन्? सांख्यदर्शने। सांख्यदर्शने। साधु। अन्ये अपि वदन्तु। युधिष्ठिरात् शिवः पृथक् शक्तिभिन्नः इति एकः, शिवो शक्तिभिन्नः इति कुत्रचित् मया स्मर्यते, किन्तु सोर्स् न जानामि इति कृत्वा त्यजामि। हाँ, वदन्तु वदन्तु। So I said युधिष्ठिरात् पृथक् भीमः। युधिष्ठिरात् भीमः पृथक् अथवा पृथक् भीमः, कथमपि साधु। न शिवो शक्त्या युक्तः एवमस्ति, क्षम्यतां, सहस्र सौन्दर्यलहरी मधुन। शिवो शक्त्या युक्तः यदि भवति तदा सः प्रभवितुम् इदं जगत् प्रभवितुं समर्थः। कदा? यदा तेन साकं शक्तिः वर्तते। यदि शक्तिः एव नास्ति, किमपि न कर्तुं शक्नोति शिवः इति कृत्वा वन्दे पार्वती परमेश्वरौ। अस्तु, हाँ, नंदिनी जी और शेषाद्रि जी एकम एकम वाक्यं वदन्तु। पृथक् विना नाना एतैः शब्दैः सह। जगदीशात् विना जगत् नास्ति। जगत् नास्ति, जगदीशात् विना जगत् नास्ति। साधु। श्लोकः एवं वर्तते। विना वातं विना वर्ष, कार्यात् विना सिद्धि नास्ति। हाँ, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। एवं श्लोकः तस्य एवम् अर्थं कर्तुं शक्यते। उद्यमेन विना कार्याणि न सिद्ध्यन्ति, उद्यमात् विना कार्याणि न सिद्ध्यति, उद्यमं विना कार्याणि न सिद्ध्यन्ति। राइट, गुड। तत्र प्रसिद्धम् उदाहरणं वासुदेवशास्त्री प्रददाति। वातं विना विना वर्षं, विना वातं विना वर्षं, विद्युत् प्रपतनं विना, विना हस्तिकृतान् दोषान् केनेमौ पातितौ द्रुमौ। तत्र द्रुमाः पातिताः, द्रुमौ पतितौ। तत्र वर्षा अपि न अभूत्, न वातम् आसीत्, नाम वायुः अपि तत्र नासीत्, विद्युत् प्रपतनमपि न अभूत्, तत्र हस्ति इत्यादिकमपि नास्ति, किन्तु वृक्षौ पतितौ। केन पतितौ? का लीला वर्तते इत्यादिकं कृत्वा तेन श्लोकः रचितः। अस्तु, एकं किमासीत् सूत्रम् एकवारं पठन्तु। पृथक् विना नानाभिस्तृतीयान्यतरस्यां। स्मरन्तु, महत्वपूर्णं वर्तते। विना इति शब्दस्य बहुवारं प्रयोगः भवति।
एतदपि अस्ति करोमि वा अस्तु कारयामः दुरान्तिकार्थेभ्यो द्वितीया च अधुना पंचमी तृतीये इति तु अनुवर्तते द्वितीया अपि भवति इति कथनार्थं तैः उच्यते दूर अन्तिक एतैः शब्दैः सह अथवा एतेभ्यो शब्देभ्यो द्वितीया भवति चकारग्रहणेन पंचमी अपि तृतीया अपि उदाहरणं ग्रामस्य दूरम् अथवा दूरात् अथवा दूरेण अत्र साक्षात् दूर इत्यस्मिन् शब्दे किं भवति द्वितीया भवति पंचमी भवति तथा तृतीया अपि भवति तथैव अन्तिकम् इति शब्दः खलु अन्तिकम् इति शब्दात् द्वितीया पंचमी तृतीया इति कर्तव्या उदाहरणं पश्यामः ग्रामस्य दूरम् इति वाक्यं कर्तुं शक्यं ग्रामस्य दूरं मम गृहम् अस्ति अथवा ग्रामस्य दूरं ग्रामात् दूरं मन्दिरम् अस्ति ग्रामात् दूरेण सः हिमालयः अस्ति एवं किमपि कर्तुं शक्यते तथैव अन्तिकात् अन्तिकेन अन्तिकं ग्रामस्य अन्तिकात् ग्रामस्य अन्तिकं ग्रामस्य अन्तिकेन एवं वक्तव्यम् अत्र पंचमी समाप्ता अधुना षष्ठीं प्रति गच्छामः षष्ठी शेषे वस्तुतः प्रथमतया अस्माभिः अधिकरणमपि पठनीयं ततः अनन्तरं यद्यद् अवशिष्यते तत्र शेषार्थे शेषे षष्ठी कर्तव्या इति अर्थः इति तात्पर्यं तस्य अर्थं पश्यामः अत्र सूत्रार्थः एवं लिखनीयं खलु सूत्रार्थः न तु अनुवृत्ति सूत्रार्थः कः उच्यते कारक प्रातिपदिकार्थ व्यतिरिक्त स्वस्वामी भावादि संबंधः शेषः अत्र शेषः इत्युक्ते किम् यत्र साक्षात्कारक प्रवृत्तिर्न भवति अथवा प्रातिपदिकार्थः न भवति तदा यदि तत्र संबंधः दर्शनीयः भवति तदा तत्र षष्ठी विभक्ति कर्तव्या शेष इत्युक्ते किं कारक भिन्नं प्रातिपदिक भिन्नं यद् अवशिष्यते तत् शेष इति शब्देन उच्यते किं तत् संबंधः कीदृशः संबंधः तत्र बहवः संबंधाः भवन्ति उदाहरणरूपेण तैः स्वस्वामी भाव इत्यादि संबंध इति उक्तं संबंधाः पश्यामः उदाहरणं प्रदीयते राज्ञः पुरुषः अस्ति कस्य पुरुषः तस्य स्वामी कः राजा इति स्वामी तेन स्वामिना सह संबंधः अस्ति इति कृत्वा स्वस्वामी भाव संबंध राज्ञः पुरुषः इति अर्थः सः एकः स्वस्वामी भाव संबंध नाम समथिंग बिलोंगिंग टू समवन लाइक पुरुषः बिलोंग्स टू किंग द किंग्स मैन वी से राइट ओके अनदर एग्जांपल मम गृहम् इति द्वितीयम् उदाहरणं मम अहं स्वामी अस्मि इति कृत्वा अहं स्वामी मम संबंध गृहात् वर्तते इति कृत्वा मम गृहम् इति शेषार्थे संबंधार्थे षष्ठी विभक्ति अयम् एकः संबंधः स्वस्वामी भाव संबंध द्वितीयम् अवयवी भाव संबंधः नाम किं पार्ट एंड पर्सन राइट अंग अंगी वी कॉल इट उदाहरणं किं वृक्षस्य शाखा वृक्षः अंगी वर्तते तस्य अंगं किम् इति चेत् शाखा इति अंगं हस्तः इज अ पार्ट ऑफ व्हाट शरीरस्य हस्तः अथवा पशोः पादः अस्ति कस्य पादः पशोः द्वितीयः संबंधः समाप्तः जन्यजनकः संबंधः अयमपि अपरः जन्य कः
पुत्रः जन्यः जनितः, जनकः तस्य कः, पितुः, पिता इति जनकः, पुत्रः इति जन्यः, father's son. So to show that janya janaka sambandha, we could say, we could use षष्ठी विभक्ति. प्रकृति विकृति भाव संबंध, प्रकृति विकृति भाव संबंध इति अपि एकं वर्तते. प्रकृति नाम किं, यत् मूलं वर्तते. यथा प्रकृति सांख्यदर्शने प्रकृति भवति, प्रकृति प्रकृति एव. ततः कोऽपि विकारः जायते, तस्य विकारात् यद् वस्तु उपजायते तन्भवति विकृति. उदाहरणं किं, सुवर्णस्य कंकणं. सुवर्णम् इति प्रकृति वर्तते, तस्याः प्रकृतेः विकृतं रूपं किं, कंकणं, कटकं, कण्ठहारं, मङ्गलसूत्रम् इत्यादिकं. यत् सुवर्णेन निर्मीयते तत् सर्वं विकृतिरूपेण उपस्थाप्यते इति अर्थः. अस्तु, इमं तु इतोपि तत्र सम्बन्धाः भवन्ति. यदा वेदान्तशास्त्रं पठन्ति तत्र अनुबन्धचतुष्टयं प्रदास्यन्ति अथवा ते वदन्ति, अनुबन्धविषये वदन्ति. जानन्ति वा किमस्ति अनुबन्धः? अनुबन्धः नाम कि वेदान्तिनः वदेयुः. अधिकारी, विषय, प्रयोजन, संबंध इति अनुबन्धचतुष्टयं भवति. अधिकारी ही पठति. किं पठति? ग्रन्थं पठति. ग्रन्थपठनेन किं जायते? ज्ञानं जायते खलु इति कृत्वा ग्रन्थः जनकः वर्तते. कस्य जनकः? ज्ञानस्य जनकः इति कृत्वा तत्र जन्यजनकभावसम्बन्धः वर्तते इति एकः अर्थः. बोध्यबोधकः इति अपरः. अत्र अधिकारी कः वर्तते? बोध्य वर्तते. सः जानाति, सः ज्ञास्यति, सः अवगमिष्यति इति कृत्वा सः बोध्यः व्यक्तिः. बोधकः कः इति चेत् ग्रन्थः बोधकः भवति. ग्रन्थः तं बोधयति इति कृत्वा बोध्यबोधक संबंध. प्रतिपाद्य प्रतिपादक संबंध. प्रतिपाद्य किं? विषयः. प्रतिपाद्यः विषयः. जीवब्रह्मणः ऐक्यं प्रतिपाद्यते. जीवब्रह्मणः ऐक्यम् इति विषयः वर्तते. विषयः तथा ग्रन्थः, अनयोः मध्ये कः सम्बन्धः? प्रतिपाद्य प्रतिपादक भाव सम्बन्धः एवमस्ति. एतादृशः बहवः सम्बन्धः तत्र प्रतिपाद्यते.